हरे श्रीनिवस रविशिशुचि नाम विषये निरालोके लोके, लोके निवसति हि शिवसमानिवसं विशुद्धे ते शुद्ध विशकविशस योमजनकम् शरीरं शम्भो शशिमिहरवक्षेरुयुगम् तवात्मानं मन्ये भगवति नवात्मा मनगम् अत शेषशेषी त्रय इमय साधनचय स्थितसम्बन्धो वा समररसपरानन्दापरयो मनसं योम त्वं मरुदसि मापस्वं भूमि स्वयि परिणत्वाया न हि परम् त्वमेवा स्वात्वानां परिणमयितुं विश्ववपुषा चिदानन्दकारं शिवयुवतिभावेन बिभ्रशे तव ज्ञाचक्रः सं तपस्नशिकोटिज्युतिधरं परं शम्भो वन्दे परिमिलिता परचिता यमाराध्यान् भक्त रविशशिशुचि नाम विषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्ध, शुद्ध स्फटिकविशदं व्योमजनकम् ಶಿವ ಸೇವೆ ದೇವನ ಸನ ವ್ಯವಸಾಂತ್ಯ ಶಶಿ ಕಣಸಾರೂಪ್ಯ ಸರಣೇ ವಿಧುತವಿಲಸತಿ ಚಕೋರೀವ ಜಗತಿ ಸನ್ಮೀಲ ವಿತ್ಗ ಅಮಲಮಕರಂದಕರಿಶಿ करिसिकं भजेऽहं स द्वन्द्वं किमपि महतां मानसचरं यदा लापा यदा लापाष्टादा दशगुणविणिता विद्या परिणति यदा दत्ते दोषा गुणमखिलमध्वापवैव तव स्वादिष्टानि हुतहमधिष्ठाया निरतं तमीडे संवत्तं जननी महतीं ताज समया तमिळ सर्वत्थं यदा लोके लोकान् दहति महती क्रोधकलिते दयाद्याया दृष्टि शिशिरमुपचारुं रचयति तटित्वं तं शक्त्या तिमिरपरिपङ्क्तिस्तु सुरणया सुरनारत्नाभरण पर्णदे दूद्रधनुषम् स्तव श्यामम् मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरिमिहिरतप्तं त्रिभुवनम् स्तवादारे मूले लास्य परया नवात्मानम् अन्ये नवरसमहाताण्डवनटम् उमाभ्यामेताभ्या मुदयाविधिमुद्दिष्टदमया सनाताभ्यामजन्ये जनकजननि मज्जगदिदम् गत्यैर्माणि कृत्वं गगनमणिभिः सान्द्रघटितम् किरीटं ते हैमं हिमगिरिसुते कीर्तयति ह्यः अच्छाय च्युत चुशरणशबलं चन्द्रकषकलं दनुः सौशोनासीरं शो नासीरं किमति नानिबद्धाति शिवं दुनेतुदां न स्तुलतददलितेन्दीवरवनम् घनस्तिग्धशक्नं चिकुरनि कुरुकुम्भ शिवे यदीयं सौरभ्यं सहजमुपलुब्धं सुमनसो वसन्त्यास्मिन्मन्ये वलमतनवाटी विटपिनाम् तनोतु क्षेमं नस्तवा परिवाह्य स्तोत्राणि वैवसीमन्तस्तरणी वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा द्विषां बन्दैर्बन्दी कृतमिव न विनार्किरणम् अरालै शोभाव्यादा अकलिताभासा श्रीभिरलग्ैः परीतं ते वक्त्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचिचिञ्चिल्करुचिरे सुगन्धौ मादयन्ती स्मरदहनचक्षूर्मदुलिपः ललाटं लावण्य ला द्युतिविमलमाभाति तव द्वितीयं तन्मन्ने मुकुटघटितं चन्द्रकलशं चन्द्रकलशकलम् चन्द्रशकल विपर्यासा दुभयमपि सम्भूय छमितः सुदालेपस्यूती परिणमति रागा हिमकरा किञ्चि दुवनवय बंगवसनिनी। त्वदीये नेथाभ्यां धृतगुणम् द्रतगुणम् धनुर्मन्ने सव्येतरकरग्रहितं प्रतिपते प्रकोष्ठे मुष्टौ च स्थगयति थरामुमे। अहसूते सव्यं तव नयनर्कात्मकतया श्रिया वामं ते स्रजति रजनीनायकतया अतीये ते द्रष्टिर्धरदलिहे माम्बुजरुचि समादत्ते सन्ध्यं दिवसनिशयोरन्तरारिच्छरिं छरिं विशालाकल्याणी स्फुटिरुचिरयोध्याकुवलये कृपा दारा दारा किमपि मधुरा भोगवती का आवंती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्वा नाम व्यवहरण योग्या विजयते व्यवहरण योगा हरे श्रीनिवास